इन्द्रकृतं लक्ष्मीस्तोत्रम् ॐ नमः कमलवासिन्ये नारायणे नमो नमः कृष्णप्रियाय साराय पद्माय च नमो नमः पद्मपत्रेक्षणाय च पद्मस्याय नमो नमः पदमासनाय पद्मे नमो नमः सर्वसंपत्स्वरूपाय सर्वदात्रे नमो नमः सुखदाए मोक्षदाय सिद्धिदाय नमो नम हरिभक्तिर्षदात्र नमो नमः कृष्णवक्षासिताय च कृष्णेशाय नमो नमः कृष्णशोभास्वरूपाय रत्नपद्मे च शोभने सम्पत्यधिष्ठातृदेवे च महादेवे नमो नमः सस्याधिष्ठातृदेवे च सस्याय च नमो नमः नमो बुद्धिस्वरूपाय बुद्धिदाय नमो नमः वैकुण्ठेया महालक्ष्मीर्लक्ष्मीक्षीरोदसागरे स्वर्गलक्ष्मीरिन्द्रगेहे राजलक्ष्मीर्नृपालये गृहलक्ष्मीश्च गृहिणां गेहे च गृहदेवता सुरभिसागवां माता दक्षिणायज्ञकामिनी अदितिर्देवमाता कमलातं कमलालये पाहातं च हविर्दाने कव्यदाने स्वधा स्मृता त्वं हि विष्णुस्वरूपा च सर्वाधारावसुन्धरा शुद्धसत्त्वस्वरूपात्मं नारायणपरायणा क्रोधहिंसा वर्जिता च वरदा च शुभानना परमार्थप्रदात्वं च हरिदासप्रदा परा यया विना जगत् सर्वं भस्मीभूतमसारकम् जीवनृतं च विश्वं च शवतुल्यं ययाविना सर्वेषां च परापं हि सर्वबान्धवरूपिणी यया वीनां न सम्भाषो बान्धवैर्बान्धवा सदा भयाहीनो बन्धुहीना भया युक्ता स बान्धवा धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी यथा माता स्तनन्धानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपतः मातृहीनास्तनत्यक्ता स चेज्जीवति दैवता वयाहीनो जना कोऽपि न जीवत्येव निश्चितम् सुप्रसन्नस्वरूपात्मं मां प्रसन्ना भवाम्बिके वैरिग्रस्तं च विषयं देहि मह्यं सनातनी वयं यावत् वयाहिना भिक्षुकः सर्वसम्पद्विहीनाश तावदेव हरिप्रिये राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी कीर्तिदेहि धनं देहि यशोमयं च देहि वै कामं देहि मतिं देहि देहि हरिप्रिये ज्ञानं देहि च धर्मञ्च सर्वसौभाग्यमिस्थितं प्रभावं च प्रतापं च सर्वाधिकारमेव च जयं पराक्रमं युद्धे परमेश्वर्यमेव च इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं या पठेन्नरा कुबेरतुल्यास भवेत् राजराजेश्वरो महन् सिद्धस्तोत्रं यदि पठेत् सोऽपि कल्पतरुनराः पञ्चलक्षजपेनैवतसिद्धिर्भवेर्नृणाम् सिद्धिस्तोत्रं यदि पठे समेकं च संयताः महासुखी चेंद्र श्री ब्रह्मवैवर्त महापुराणे इंद्रकृत लक्ष्मी स्तोत्र संपूर्ण आपल्या समर्पण मराठी चॅनलचा व्हिडिओ आवडल्यास लाईक सबस्क्राईब व शेअर करायला विसरू नका व नवीन व्हिडिओसाठी बेल ऐकून प्रेस करा धन्यवाद